ॐ अग्निर्न पातु कृत्तिकाः नक्षत्रं देवमिन्द्रियम् इदवासां विचक्षणम् अविरासञ्जुहोधना यस्य भान्तिरश्मयो यस्य केतवः यस्येमा विश्वभुवनानि सर्वा सकृत्तिकाभिरभिसंवसानः अग्निर्नो देवः सुविदे ददातु। ॐ अग्निर्न पातु कृत्तिकाः नक्षत्रं देवमिन्द्रियम् इदवासां विचक्षणम् अविरासञ्जुहोधना यस्य भान्तिरश्मयो यस्य केतवः यस्येमा विश्वभुवनानि सर्वा सकृत्तिकाभिरभिसंवसानः अग्निर्नो देवः सुविदे ददातु। ॐ अग्निर्न पातु कृत्तिकाः नक्षत्रं देवमिन्द्रियम् इदवासां विचक्षणम् अविरासञ्जुहोधना यस्य भान्तिरश्मयो यस्य केतवः यस्येमा विश्वभुवनानि सर्वा सकृत्तिकाभिरभिसंवसानः अग्निर्नो देवः सुविदे ददातु। ॐ अग्निर्न पातु कृत्तिकाः नक्षत्रं देवमिन्द्रियम् इदवासां विचक्षणम् अविरासञ्जुहोधना यस्य भान्तिरश्मयो यस्य केतवः यस्येमा विश्वभुवनानि सर्वा सकृत्तिकाभिरभिसंवसानः अग्निर्नो देवः सुविदे ददातु। ॐ अग्निर्न पातु कृत्तिकाः नक्षत्रं देवमिन्द्रियम् इदवासां विचक्षणम् अविरासञ्जुहोधना यस्य भान्तिरश्मयो यस्य केतवः यस्येमा विश्वभुवनानि सर्वा सकृत्तिकाभिरभिसंवसानः अग्निर्नो देवः सुविदे ददातु। ॐ अग्निर्न पातु कृत्तिकाः नक्षत्रं देवमिन्द्रियम् इदवासां विचक्षणम् अविरासञ्जुहोधना यस्य भान्तिरश्मयो यस्य केतवः यस्येमा विश्वभुवनानि सर्वा सकृत्तिकाभिरभिसंवसानः अग्निर्नो देवः सुविदे ददातु। कृत्तिका नक्षत्रदेवतायै अग्नये नमः। मम कृत्तिका नक्षत्रदोषवशात् सम्भावित समस्तदोषान् नाशय नाशय सर्वानुकूलं प्रयच्छ प्रयच्छ सकलकार्यविजयं प्रयच्छ प्रयच्छ। ॐ अग्नये नमः। ॐ अग्नये नमः। ॐ अग्नये नमः।